सरस्वत्यै नमः। ॐ श्री वेदपुरुषाय नमः। ॐ श्री गुरुभ्यो नमः। हरिः ॐ। अपवित्रः पवित्रो वा सर्वावस्था गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्यभ्यन्तरस्सुजिः पुण्डरीकाक्षः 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 पुनातु। ॐ आदौ दीपाराधनं कृत्वा अग्निनाग्निः समिध्यते कबरगृहपतिर्युवा हव्यवाज्जुह्वास्यः दीपब्रह्मरूपेण सर्वेषां हृदि संस्थितः तस्त्वां स्थापयामि यज्ञमदज्ञानमपाकुरु दीपराजाय विद्महे सुरः प्रकाशाय धीमहि तन्नो दीपः प्रचोदयात्। ॐ श्रीदीपदेवताभ्यो नमः। नानाविधपरिमलपत्रपुष्पाक्षताञ्जलिं समर्पयामि। नमस्करोमि देवीं वाचमजनयन्तदेवास्तां विश्वरूपाः पशवो वदन्ति। अयं मुहूर्तस्तु मुहूर्तोऽस्तु शिवो नाम रूपाभ्या देवी सर्वमङ्गला तयोः संस्मरणात् पुंसा सर्वतो जयमङ्गलम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तुते। ॐ श्रीवेदभगवते नमः। ॐ श्रीलक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। ॐ वाणीहिरण्यगर्भाभ्यां नमः। ॐ शशिपुरन्दराभ्यां नमः। ॐ अरुन्धती वसिष्ठाभ्यां नमः। ॐ श्रीसीतारामाभ्यां नमः। ॐ श्रीराधाकृष्णाभ्यां नमः। इन्द्राद्यष्टदिक्पालकदेवताभ्यो नमः। ॐ आदित्यादिनवग्रहदेवताभ्यो नमः। क्षेत्राधिष्ठानदेवताभ्यो नमः। ॐ ग्रामदेवताभ्यो नमः। कुलदेवताभ्यो नमः। सर्वेभ्यो महाजनेभ्यो नमः। नमस्तु आगमार्थं तु देवानां गमनार्थं तु रक्षसाम्। गुरुगन्धारभं तत्र देवता स्वानलाञ्छनम् आचम्याम्। केशवाय स्वाहा। ॐ नारायणाय स्वाहा। ॐ माधवाय स्वाहा। ॐ गोविन्दाय नमः। विष्णवे नमः। ॐ मधुसूदनाय नमः। ॐ त्रिविक्रमाय नमः। ॐ वामनाय नमः। श्रीधराय नमः। ॐ ऋषिकेशाय नमः। पद्मनाभाय नमः। ॐ दामोदराय नमः। सङ्कर्षणाय नमः। ॐ वासुदेवाय नमः। ॐ प्रद्युम्नाय नमः। ॐ अनिरुद्धाय नमः। पुरुषोत्तमाय नमः। ॐ अधोक्षजाय नमः। नारसिंहाय नमः। ॐ अच्युताय नमः। जनार्दनाय नमः। ॐ उपेन्द्राय नमः। ॐ हरये नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ उत्तिष्ठन्तु भूतपिशाचाः एते भूमिभारकाः। तेषामविरोधेन ब्रह्मकर्मसमारभे। ॐ अतः प्राणानायम्य। ॐ भूः ॐ भुवः ॐ शिवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ज्योतिरसोमृतं ब्रह्मभूर्भुवस्वरो मम उपात्त समस्तदुरितक्षयद्वारा परमेश्वरप्रीत्यर्थं शिवशम्भोराज्ञया वर्तमानस्य अद्य ब्रह्मणः प्रियपदार्थे श्वेतवराहकल्पे वस्वतमन्वन्तरे कलियुगे बाधे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे श्रीशैलस्य वायुव्यदिग्भागे गोदावरीतीरे वासरपुण्यक्षेत्रे समस्तदेवता ब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन षष्ठी संवत्सराणां मध्ये स्वस्ति श्रीक्रोधिनाम संवत्सरे उत्तरायणे ग्रीष्म
ऋतौ ज्येष्ठमासे कृष्णपक्षे पञ्चम्यां शुभपुण्यतिथौ शुभवासरयुक्तायां शुभनक्षत्रे शुभयोगे शुभकरणा एवं गुणाशना विशिष्टायां शुभतिथौ परब्रह्मगोत्रोद्भवस्य वेदविद्यानन्दगिरिस्वामिनः संकल्पित श्रीवेदभारतीपीठदिनदिनाभिवृद्ध्यर्थं సంపూర్ణ ఆరోగ్య సిద్ధ్యర్థం భక్తులందరూ కూడా తమ వద్ద నడుపులచి తమ తమ గోత్రనామా చెప్పుకోగలరు. పరబ్రహ్మ గోత్రోద్భవాయాః జ్యోతిప్రియానందమాదాజీనాయాః సంపూర్ణ ఆరోగ్య సిద్ధ్యర్థం వాళ్ళు మా వాళ్ళు ఉన్నారు, నేను పెట్టుకున్నాను. భక్తులుగా పలకండి. అస్మాకం సహ కుటుంబానాం క్షేమ స్థైర్య విజయ అభయ ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మ అర్థ చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం బ్రహ్మ విష్ణు మహేశ్వరాణాం సరస్వతి లక్ష్మీ దుర్గాణాం అనుగ్రహ సిద్ధ్యర్థం సర్వదా సర్వకార్యేషు దిగ్విజయ సిద్ధ్యర్థం సమస్త త్రయస్త్రింశత్ కోటి దేవతా అనుగ్రహ ద్వారా గృహే గ్రామే సర్వమంగళ ప్రాప్త్యర్థం శ్రీ భవానీ శంకరస్వామి దేవతా ఉద్దిశ్య శ్రీ భవానీ శంకరస్వామి దేవతా ప్రీత్యర్థం యావచ్చక్తి ధ్యాన ఆవాహనాది షోడశోపచార పూజా సహిత రుద్రాభిషేక సహిత మహాహారతి కరిష్యామహే కలశారాధనం కరిష్యే కలశం గంధపుష్పం క్షురైరాభ్యర్చ కలశస్య ముఖే విష్ణుః కంఠే రుద్రస్య శిరః మూలే తత్ర స్థితో బ్రహ్మ మధ్యే మాతృణాత్మదాః చక్షుఃసాగర సర్వే సప్తద్వీపావసుంధరా ఋగ్వేదో చతుర్వేదः సామవేదో యథర్వణः అంగే చ సహితాः సర్వే కలశా ఉపసమాశ్రితాः ఆయాంతి దేవపూజా తం ధృతక్షయకారకాः గంగే యమునే కృష్ణే గోదావరి సరస్వతి నర్మదే సింధుకావే యోజనేస్మిన్ సన్నిధిం కురు అథ కలశోదకేన పూజా ద్రవ్యాణి సంప్రోక్ష్య దేవం ఆత్మానం చ సంప్రోక్ష్య अपवित्रः पवित्रो वा सर्वावस्था गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सबाह्य भृन्दरस्थितिः पुण्डरीकाक्षः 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 पुनातु
नामश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पदानशृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। सर्वोपचारार्थी जलगन्धपुष्पक्षताञ्जलिं समर्पयामि नमस्करोमि। ॐ श्रीभवानी शङ्करस्वामिने नमः। ध्यायामि आवाहयामि नवरत्नखचितहेमसिंहासनार्थे अक्षता समर्पयामि। पादयोः पाद्यं समर्पयामि। हस्तेषु अर्घ्यमर्घ्यं समर्पयामि। मुखे शुद्धम् आचमनीयं समर्पयामि। स्नायामि स्नानम् आरभे। पापोहिष्ठामयो भवः प्राण ऊर्जे ददातना महेरणाय चक्षसे योमः शिवतमोरजः तस्य वाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमावभो यस्य क्षयाय चिन्वता आपो जनयथा जनः। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यवहुतोतैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या दयशु शिवतमा शिवं बभूवते धनुः शिवा शरव्या यादवतया नो रुद्रमृडया यादिरुद्रशिवा धनुरघोर पावकाशिनी तया नस्तनुभाषन्तमया गिरिशन्दाभिजागशीः या वृषं गिरिशन्दहस्ते बिभर्षस्तवे शिवाङ्गिरित्रदा कृमाहि गुञ्जेः पुरुषं जगत् शिवेन वजसा मा गिरिशाक्षावदामसि यथा नः सर्वमिज्जगदयक्ष्मं सुमना असत् अध्यवोचदधिभक्ता प्रथमोदयो भुजग अहीगश्च सर्वान् जुम्भयन् सर्वाश्च यादधान्यः असौ यस्ताम्रो अरुणमुदबभ्रुः सुमङ्गलः ईजीवां रुद्रा अभितो दिक्षुष्टिता सहस्रशो वै भागुं हिरणीमहे असव्यो वसर्पतिः नक्रीभो विलोहितः उदैनं भूमा अदृहन्नुदः ह्यः उदैनं विश्वाभूतानि सदृष्टो हृदयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेधुषे अथो ये अस्य सत्त्वानो हन्ते भोगधन्नमः प्रमुञ्चधन्वनस्त्वमुभयोरार्त्रयो जां याश्च देहस्थ इषवः पदात भगवो वपा भवतत्यधनुस्त्वं सहस्रा कृषदेषु थे निशीर्य शल्याणां मुखा शिवो नः सुमनः भवा विज्जन्तनः कपर्दिनो विशल्यो मानवागुं हुता अनीशन्नस्येषवा भुरस्य निहं गतिः या देहीतिर्मीदुष्टमहस्ते बभूवति धनुः तयास्मान् विश्वतस्त्वमयुक्ष्मया परिभुजा नमस्ते अस्मायुधायानायदाय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिधीधन्वनो हीति हस्मा कृणक्तु विश्वदः अथो ययुधिस्तभाधे अस्मन्निधेहितं शुम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाय काल निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वं च पदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पदये नमो नमः सस्पृञ्जराय विषीमदे पथीनां पदये नमो नमो बभ्युषाय विभ्याधे नाम पदये नमो नमो हरिकेशायोपवीतिने पुष्टाणां पदये नमो नमो भवस्य हेत्यै जगता पदये नमो नमो रुद्रायादिताभिः क्षेत्राणां पदये नमो नमः सूतायाहन्याय वनानां पदये नमो नमो रोहिताय स्थपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय
पदये नमो नमो भृगन्तये वारिवस्कृतायौषधीनां पदये नमो नमः उच्चैर्घोषाय क्रन्दयति भक्तीनां पदये नमो नमः कृष्णभीताय धावति सत्त्वनां पदये नमः हर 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 नमः सोमाय च रुद्राय च नमस्ताय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अग्रे दानीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोद्धवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्ते ध्याय च गोल्याय च नमः पायाय च वायाय च नमः प्रतरणाय च शरणाय च नमः नार्याय च लास्याय च नमः शिष्याय च भेर्याय च नमः शिरस्याय च प्रभास्याय च नमैर्याय च प्रपथ्याय च नमः त्रिगुंशिराय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गुह्याय च गृह्याय च नमस्तैव्याय च गिह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्टाय च नमः पावंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्याय च सूर्याय च नमः पर्याय च पर्णशद्याय च नमो पगुरमाणाय च बिभ्रते च नमः ह्रियते च प्रक्षिदते च नमो भक्तिरिकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणवेभ्यो नमो विचिन्वत्केभ्यो नमः निर्हतेभ्यो नमामिवत्किभ्यः त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् निर्वादिकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवनादिवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषस्य धन्वायो विश्वस्य क्षयति भिक्षजस्य यक्ष्वामहे सौः मनसाय रुद्रन्नमो हृदेवमसुरन्दवस्यायं मे हस्तो भगवानयं मे भगवत्तरः अयं मे विश्वभेषजो यगुं शिवाभिमर्शनः इति सहस्रमयुतं बाषा मृत्योमर्त्याजहन्तवे तान्यज्ञस्य मायया सर्वानवयजामहे मृत्यभिः स्वाहा मृत्यभिः स्वाहा प्राणानां ग्रन्थिरसि रुद्रो माविशान्तकः नीनाप्याय स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे भाहि सदा शिवो ॐ श्री भवानी शङ्करस्वामिने नमः चोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धम् आचमनीयं समर्पयामि अभिवस्त्राः सुवसनान्यर्षाभिधेनो सुदुघाः पूयमानाः चन्द्राभक्तवेनो हिरण्याभ्युष्पा दधिनो देवसोमा ॐ श्री भवानी शङ्करस्वामिने नमः अक्षतान् समर्पयामि यज्ञोपवीतार्थे अक्षतां समर्पयामि तद्वारान् दुराधर्षान् नित्यपुष्टाङ्गधीशिनीम् ईश्वरीगं सर्वभूतानां तामिहोपक्वये श्रियम् ॐ श्री भवानी शङ्करस्वामिने नमः गन्धं समर्पयामि गन्धस्योपरि अलङ्करणार्थं कुङ्कुमं समर्पयामि अदपुष्पैः पूजयामि ॐ निधनपतये नमः ॐ निधनवतान्तिकाय नमः ॐ ऊर्ध्वाय नमः ॐ ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः ॐ हिरण्यलिङ्गाय नमः ॐ सुवर्णाय नमः ॐ सुवर्णलिङ्गाय नमः ॐ दिव्याय नमः ॐ दिव्यलिङ्गाय नमः ॐ भवाय नमः ॐ
भवलिङ्गाय नमः सर्वाय नमः ॐ शरवलिङ्गाय नमः शिवाय नमः ॐ शिवलिङ्गाय नमः ज्वलाय नमः ॐ ज्वललिङ्गाय नमः आत्माय नमः ॐ आत्मलिङ्गाय नमः परमाय नमः ॐ परमलिङ्गाय नमः तत्सोमस्य सूर्यस्य सर्वलिङ्गग्रस्ता भगति वाणिमन्त्रं पवित्रम् ॐ श्रीभवानी शङ्करस्वामिने नमः नाभितपरिमलपत्रपुष्पाक्षराञ्जलिं समर्पयामि नमस्करोमि